कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। सर्वेभ्यो नमस्कारः। वयम् अन्तिमस्य 13 श्लोकस्य मन्त्रस्य अनुसन्धानं कुर्वन्तः स्मः। तं श्लोकम् एकवारम् आरम्भे पश्यामः। तस्मै स विद्वान् उपसन्नाय सम्यक् प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषं वेद सत्यं प्रोवाचतां तत्त्वतो ब्रह्मविद्याम्। एष एव श्लोकः भगवत्पादैः स्वीकृतः। तदग्रिमश्लोके अस्ति विद्वान् स तस्मै उपसत्तिनीयुषे मुमुक्षवे साधु यथोक्तकारिणे प्रशान्तचित्ताय शमान्विताय तत्वोपदेशं कृपयैव कुर्यात् इति विवेकचूडामणौ समानः आशयः स्वीकृतः। तस्मै स विद्वान् किमपि कर्मनिरतः न इति शास्त्रं विधानं करोति। यतः गुरुः किमपि एक्शन फील्ड मध्ये अस्ति चेत् तत् न फलति। तस्य शिष्यः अपि तस्य अनुकरणं करोति। अतः सः दोषः शिष्यस्य अस्ति इत्यतः सर्वम् अतीत्य स्वरूपनिष्ठरूपेण विद्यमानस्य तस्य गुरोः समीपं गत्वा न हि कर्मिणो ब्रह्मनिष्ठता संभवति इति भगवत्पादाः भाष्ये वदन्ति। अतः कर्मातीत्य अकर्मस्थितौ विद्यमानं गुरुम् उपसर्प्य विधिवत् उपसन्नं प्रसाद्य पृच्छेत्। किं पृच्छेत्? अक्षरं पुरुषं सत्यम्। अतः शिष्यः प्रशान्तचित्तः स्यात्, शमादिषट्क सम्पत्तियुक्तः अक्षरं पुरुषं वेद सत्यम्। अक्षरं सत्यं नाशरहितं तत् भगवत् स्वरूपं ब्रह्मस्वरूपं स्वहृदये अनुभूयमानं स्वशिष्याय उपदिशति। प्रोवाच प्रब्रूयात् इत्यर्थः। अत्र छान्दसो लिट् प्रयोगो विध्यर्थे इति भावः इति वदति। प्रोवाच इति यद्यपि अत्र लिट् लकारः प्रयुक्तः तथापि अत्र विधि एव वक्तव्यः। उपदेशं करोतु इति गुरोः समीपं वक्तव्यं नास्ति, सः उपदिशति एव। यतः शिष्यस्य सा उपस्थितिः एव गुरोः निर्बन्धं करोति उपदेशाय। उपदेशं कारयति, तं वाचयति। अतः श्रुतिः प्रोवाच इत्येव प्रयोगं करोति। गुरुः उपदेशं कृतवान् इत्येव प्रयोगः अस्ति। किन्तु उपदेशं कुर्यात् इति विधिरूपेण अस्ति। श्रुत्यर्थोऽपि तथैव अस्ति। तत्त्वतो यथा उपदेशे कृते सः शिष्यः तत्त्वे प्रतिष्ठितः स्यात् तथा उपदेशं सः कुर्यात्। भागवतम् आरम्भे एव वदति यत्किञ्चित् कर्माचरणं करोतु तस्य परिणतफलं तत्त्वज्ञानं भवेत्। धर्मार्थकामानां सर्वेषां प्रयोजनं तत्त्वज्ञानमेव, अन्यत् किमपि प्रयोजनं नास्ति। तत्त्वस्य ज्ञानाय। तत्त्वम् इत्युक्ते अर्थः कः? तत्त्वम् इत्युक्ते भगवान्, तत्त्वम् इत्युक्ते ब्रह्म, तत्त्वम् इत्युक्ते परमात्मा। वदन्ति तत् तत्त्वविदस्तत्त्वं यज्ञानमद्वयं ब्रह्मेति
परमात्मेति भगवान् इति शब्द्यते। ब्रह्म परमात्मा भगवान् इति नामानि एव विभिन्नानि किल। तं परमपुरुषं तत्त्वतः एकं गीतं गायति किल, एप्पडि पाडिनरो अप्पडि पाडनान् इति। एवमेव वास्तविकरूपतया तां ब्रह्मविद्याम् उपदिशेत्। शिष्यस्य प्रज्ञा यथा स्वरूपे प्रतिष्ठिता स्यात् तथा उपदेशः कर्तव्यः। शिष्याय निर्विकल्पा प्रज्ञा साक्षात्कृता यथा स्यात् तदेव तत्र अग्रिम एक श्लोकः अस्ति। यया यया भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सा सैव प्रक्रियेह स्यात् साध्वी सा च अनवस्थिता। यथा उपदेशे कृते प्रज्ञा स्वरूपे निष्ठा स्यात्, सः सोऽहमस्मि इति प्रत्यभिज्ञां साक्षात्कारं शिष्यः लभेत तथा सः उपदेशं कुर्यात्। आचार्यस्यापि अयं नियमः यत् न्यायप्राप्त शिष्य निस्तारणम् अविद्या महोदधेः इति भाष्यं वदति। परमभक्त्या उपसन्नं शिष्यं संसार सागरात् तारयेत् इति नियमः आचार्यस्यापि। स तरति स अन्यानपि तारयति इति। तरति शोकम् आत्मवित् अहेतुना अन्यानपि तारयन्तः। अत्र एकं श्लोकं विवेकचूडामणौ वयं द्रष्टुं शक्नुमः। शान्ता महान्तो निवसन्ति सन्तः वसन्तवल्लोकहितं चरन्तः तीर्णा स्वयं भीमभवार्णवं जनान् अहेतुना अन्यानपि तारयन्तः। संसार सागरे मग्नः भूत्वा अगतिकतया कंपमानः अस्ति शिष्यः, मां रक्षतु इति कथने सद्गुरुः समुद्रस्य मध्यम् आगतः इति। कथम् आगतवान्? संसारसागरस्य मध्यं विमानं स्वीकृत्य आगतवान् वा अथवा मघानौकां स्वीकृत्य आगतवान् वा इत्युक्ते सः एकां लघुपेटिकां स्वीकृत्य शिष्यस्य नेत्रे अञ्जनं योजितवान्। लवणजलं पीत्वा आसन्न मरणस्य शिष्यस्य कृते किमर्थम् अञ्जनम् इत्युक्ते अञ्जनलेखन अनन्तरं पश्यति सः समुद्रः एव न दृश्यते। तावदेव अनृताम्बुधिम्, अनृतम् अस्ति तद् अम्बुधिः अनृतः सर्वत्र तत् ब्रह्मदर्शनमेव। तादृशं सः तारयति। इदञ्च व्यावहारिकदृष्ट्या न विध्यर्हः। स्वयमेव तु महाकारुणिकः करुणा प्रेरितः निस्तारयति सत्शिष्यान्। आचार्यं ब्रह्मनिष्ठम् उपनिषदपि वस्तुतया शासितुं न शक्नोति, तथापि विधिनिमित्तं वदति गुरुः उपदेशं कुर्यात्। ऐतरेय उपनिषद् भाष्यतः अत्र लिखितम् अस्ति स्वयमेव तु महाकरुणा प्रेरितः। सा महाकरुणा वस्तुतया गुरोः नियन्त्रणे नास्ति, ईश्वर शरीर संपर्कः इत्येव वदति। अन्तः विद्यमाना सा शक्तिः तं न त्यजति। अतः भगवत्पादानां प्रौढानुभूतिः इति ग्रन्थे वदति, हे वत्स शिष्यं दृष्ट्वा एकं वस्तु एव अस्ति, प्रपञ्चः नास्ति, त्वं नासि, सच्चिदानन्दं तद्वस्तु एव अस्ति। तदेव अस्ति सत्ताचित् सुखरूपमस्ति सततं नाहं न च त्वं मृषा नेदं वापि प्रदृष्टं जगत् प्रदृष्टम् अखिलं नास्तीति जानीहि भोः यत् प्रोक्तं करुणावशात् त्वयि मया तत् सत्यमेतत् स्फुटं श्रद्धत्स्वानघ शुद्ध बुद्धिरसि चेत् मात्रास्तु ते संशयाः। करुणावशात् यत् प्रोक्तं करुणावशात्, अहं करुणावशात् वदन्नस्मि। भगवत्पादाः कुत्र कुत्र करुणा करुणा इति वदति इति शब्दप्रयोगं कृतवन्तः इत्युक्ते ऐतरेय भाष्ये, छान्दोग्योपनिषद् भाष्ये महाकारुणिकेन आचार्येण प्रोच्यमानम् एतत्। अतः भवान् अस्मिन् विषये श्रद्धां करोतु। यदि भवान् शुद्ध बुद्धिः अस्ति तर्हि भवतः संशयाः सर्वे नाममात्रावशेषाः भवन्ति। महाकारुणिकेन आचार्येण वेदांत महाभैर्यां ताड्यमानायां
इति भाष्ये लिखति। गुरोः दर्शनात् परं शिष्यस्य अज्ञानं स्थातुमेव न शक्नोति। आचार्यः किं करोति? उपदेशं करोति। तत्त्वमसि, अहं ब्रह्मास्मि, सर्वं खल्विदं ब्रह्म, प्रज्ञानं ब्रह्म, अयम् आत्मा ब्रह्म इति वेदांत भेरीं वादयति। तदेव स्वामी विवेकानंद वेदांत मुरस् इति वदति। भारतीयानां कृते इदानीम् अपेक्षितं वेणुवादनं न, वेदांत भेरी वादनीया, निद्रातः ते जागरणीयाः इति। तां महाभेरीं श्रुत्वा अज्ञानं कथं स्थातुं शक्नोति? वेदांत डिण्डिमः इति चिन्मय मिशन् तेषां पुस्तकमपि अस्ति। महाकारुणिकं कञ्चित् सद्ब्रह्मविदं विमुक्तबन्धनं ब्रह्मिष्ठं यदा आसादयति, यदा वेदांतार्थ तत्त्वाभिज्ञेन परमकारुणिकेन गुरुणा प्रतिबोध्यमानः इत्येवं बहुत्र भाष्यकारः गुरोः परमकारुणिकत्वं प्रदर्श्य, गुरोः समीपम् उपदिशतु इति वक्तव्यमपि नास्ति। शिष्यस्य स्थितिं दृष्ट्वा वास्तविकी मुमुक्षुता तस्मिन् दृष्टा चेत् सः उपदेशं कृतवानेव भवति। तं साक्षात्कार स्थितिं प्रति सः नयति एव। सः आत्मसाक्षात्कारः। एष एव अस्माकम् अग्रिम विषयः। एतस्य आत्मनः स्वरूपं किम् इत्यादिकम् अग्रे वर्णयति। तत्र आत्मसाक्षात्कारः नाम किम् इति रमणभगवतः समीपं प्रश्ने भगवान् उक्तवान्, साक्षात्कारः इत्यत्र तत्र किमपि कारं किमपि नास्ति, कर्तुं किमपि नास्ति। यत् साक्षात् अपरोक्षात् ब्रह्म, यत् साक्षात् अपरोक्षतया नित्यसिद्धमस्ति, तत्र वस्तुतया कर्तुं किमपि नास्ति। सद्गुरुः यदा प्रदर्शयति तत्समये एषः शिष्यः पश्यति, तावदेव। आत्मा एव साक्षादस्ति, शरीरं साक्षात् नास्ति, अपरोक्षः आत्मा एव। आत्मा अपरोक्षम् इत्युक्ते अस्माकम् अनुभवे नित्यसिद्धरूपेण प्रकाशमानम् आत्मस्वरूपम् एव। वयं चिन्तयामः प्रपञ्चः दृश्यते, शरीरं दृश्यते इति वयं चिन्तयामः, किन्तु वयं प्रपञ्चमपि वस्तुतया न जानीमः, शरीरमपि न जानीमः। ज्ञायते किम्? अस्माकं केवलं बोधः। सप्त प्रकोष्ठे दीपं सर्वं निर्वाप्य उपविशति चेत् किं दृश्यते? किमपि अन्यत् न दृश्यते। अहम् अस्मि इति एकः बोधः ज्ञायते। तदेव एकः मात्रः सः अनुभवः, इन्द्रियाणि विना मनः विना स्वयमेव वेद्यः भवति। तत् स्वयं प्रकाशम् अस्ति, स्वस्य अस्तित्वं किल। अंधकारे प्रकोष्ठे अस्मि इति अनुभवः अस्ति। सः अनुभवः कस्य अनुभवः इति विचारं कुर्मः चेत् सः अनुभवः हस्तस्य न, पादस्य न, हृदयस्य न, मस्तिष्कस्य न, जडशरीरस्य सः अनुभवः न भवति। यतः जडशरीरं तां चैतन्यकलां न जानाति, वयं तां चित्कलां जानीमः। इरुंदु ओळिर्, एतदेव अरुणाचल स्वरूपम्। अरुणाचल अष्टके भगवान् एकं श्लोकं वदति, इरुंदु ओळिर् उनै विडुत्तु அடுத்திட தெய்வம், இருட்டினை விளக்கெடுத்து அடுத்திடலே காண். सः सच्चित् प्रकाशः कथमस्ति? अस्ति, प्रकाशते। एक्सिस्टेंस शाइनिंग फोर्थ। एक्सिस्टेंस इज कथम ज्ञायते? इज फेल्ट एस आई एम एंड इट इज एफल्जेंट। वयं जानीमः तां सत्तां त्यक्त्वा बहिः कुत्रापि विद्यमानस्य देवस्य अन्वेषणं कथमस्ति इत्युक्ते दीपं स्वीकृत्य अन्धकारस्य अन्वेषणमिव इति वदति।
प्रकाशं स्वीकृत्य गत्वा एकः अन्विष्यति। किम् अन्विष्यति? अन्धकारम् अन्विष्यति चेत् सः कदापि अन्धकारं प्राप्तुं शक्नोति वा? अन्धकारः एव न दृश्यते, सर्वत्र प्रकाशः एव दृश्यते। एतं दृष्टान्तं रमण भगवान् वदति, यतः एतस्य हस्ते प्रकाशः अस्ति, एवमेव एषः अस्तित्वस्वरूपः इत्यतः नास्ति इति एकमपि वस्तु न भवति। यतः एषः यद्यत् पश्यति तत् सर्वं भवति, यतः अस्तित्वम् अस्यैव। शरीरं पश्यति चेत् शरीरं भवति, मनः पश्यति चेत् मनः भवति, प्रपञ्चं पश्यति चेत् प्रपञ्चः भवति। अत एव भूतम् अस्ति इति पश्यति चेत् भूतं भवति, दैवम् अस्ति इति पश्यति चेत् दैवं भवति। यतः अस्तित्वम् इति तस्य स्वरूपम् अस्ति, भाति इति वदति। प्रियं, तत् प्रियमेव सुषुप्तौ निद्रायां ज्ञायते सुखरूपेण, जागृति ज्ञायते। कथं ज्ञायते? जीवने विद्यमाना सा आशा, सुखं प्राप्तुं सा इच्छा, एतत् सर्वम् आत्मनः प्रियस्वरूपमेव, स्वस्य स्वस्य समीपम्। एतद् एकवारम् अवधानं कृत्वा वयं पश्यामः चेत् ज्ञातुं शक्नुमः। एकः शिशुः अस्ति, बहु सुन्दरः शिशुः। पितरौ तं शिशुं बहु सम्यक् लालयतः अहं बहु दृष्टवान्। किञ्चित् समयानन्तरं यं शिशुं एतौ लालयन्तौ आस्तां वदतः गच्छतु गच्छतु गत्वा क्रीडतु इति वदति, वृथा पीडयतु इति वदति। एषः शिशुः तु मातरम् अत्यक्त्वा दृढं गृह्णाति। माता वदति गच्छतु गत्वा क्रीडतु। तादृशः आनन्ददायकः विषयः सः शिशुः अस्ति चेत् किमर्थं बहिः प्रेषयति? अहं मात्रं भवेयम्, एकाकी भवेयम् किल। यं कमपि आनन्दं त्यक्त्वा तत् दूरे स्थापयित्वा स्वस्थतया भवितुम् इच्छन्ति। कञ्चित् कालं तु चिन्ता नास्ति, अन्य आनन्दः भवतु, किन्तु आत्मनस्तु कामाय सर्वं प्रियं भवति। तदेव बृहदारण्यकोपनिषद् वदति। सर्वेषु जनेषु, किमर्थम् अस्माकं जनेषु वा वस्तुषु वा किमर्थं प्रियं भवति इत्युक्ते आत्मनस्तु कामाय। आत्मप्रियमेव बहु मुख्यमस्ति। यतः प्रियम् इति वस्तु अस्माकम् अन्तः अस्ति, तद् तस्य स्वरूपम् अस्ति, भाति प्रियम्। यदेव पञ्चदश्यां विद्यारण्यस्वामी वदति। अत एव गोपिकाः कृष्णम् अन्विष्य अटन्त्यः यमुनायां वदन्ति, अस्माकं शिरोलिखितं वयं भवन्तम् अन्विष्य अटामः। ते ज्ञानिनः बहु चतुराः समर्थाः, भवन्तम् आत्मा इति ज्ञात्वा ते तदेव अग्रिमश्लोके अत्र अस्ति, निश्चलतायाम् उपविशन्ति। तादृशं वयम् उपवेष्टुं न शक्नुमः खलु इत्येव अस्माकं शिरोलिखितमस्ति। कुर्वन्ति हि त्वयि रतिं कुशलाः स्व आत्मन् नित्यप्रिये पतिसुतादिभिः आर्तिदैः किं ते त्वयि रतिं कुर्वन्ति। कीदृशं कुर्वन्ति? स्व आत्मनि एव। नित्यप्रिये त्वयि। वयं तु कथं स्मः? पति सुत इत्यादिभिः आर्तिदैः। ये सुखं यच्छन्ति स्म ते सर्वे इदानीम् आर्तिदाः इति वदति। तैः वयं किं प्राप्नुमः? कुर्वन्ति हि त्वयि रतिं कुशला स्वात्मन् नित्यप्रिये पतिसुतादिभिः आर्तिदैः किं। बहिस्तात् यानि यानि सुखानि पतितः, पत्नीतः, पुत्रतः, यशस्तः, धनतः आगच्छन्ति, इवन् आरोग्यतः आगच्छन्ति। एकः ज्येष्ठः आरोग्यविषये स उक्तवान्, आरोग्यविषये विद्यमानं तत् अटाच्मेण्ट् अपि अनात्मनि विद्यमानः सः रागः एव। हेल्ति भवतु, किन्तु तस्य आश्रयं वयं कर्तुं न शक्नुमः। तद् कथम् इत्युक्ते भग्नां शाखां वृक्षे गृह्णीमः इव। यदा कदापि सा शाखा भग्ना भवेत्। वयं हेल्ति भवितुं शक्नुमः। इदानीं पश्यामः चेत् आरोग्यार्थं बहु कुर्वन्ति, कृत्वा कृत्वा तत्र बहु लिप्तः भवति, ततः स्वीकर्तुं न शक्यते। सौन्दर्यम्, आरोग्यं, धनं,
प्रियजनाः कुटुम्बजनाः अत्र भूत्वा भूत्वा वयं पश्यामः चेत् जानीमः सम्यक् तेन जायमानां पीडां वेदनाम् एतत् ज्ञानं वस्तुतया शरीरम् आरोग्यतया रक्षणाय न आरोग्यतया रक्षणं करणीयं नास्ति इति न वयं चिन्तयामः चेदपि मेडिकल साइंस संपूर्णतया उपयुज्यापि वयं परफेक्टली आरोग्येन भवितुं न शक्नुमः यतः एतस्य शरीरस्य कृते व्याधयः अपि देवताः एव यदा यदा आगन्तव्यं तदा तदा ताः देवताः आगच्छन्ति प्रत्येकं देवतायाः एकः निर्दिष्टः समयः अस्ति बुक् कृत्वा स्थापितवन्तः भवन्ति ते रूम् बुक् कृत्वा स्थापयन्ति समये आगते आरोग्यस्य समीपं वदन्ति इदानीं प्रकोष्ठं रिक्तं करोतु somebody has already booked इति वदति किं करोति एतत् सर्वम् अनात्मवस्तु एतेषाम् आश्रयेण अस्माकं स्वस्थता गच्छति आत्मनि स्थापनीयं चित्तं स्वीकृत्य आरोग्ये आहारे वयं स्थापयामः वयं चिन्तयामः कदाचित् वयं बहु बुद्धिशालिनः इति बहु शुद्धतया आरोग्यं भोजनं सर्वं रक्षन्तः स्मः इति चिन्तयति कुत्र अमेरिका देशे उपविश्य तत्र अन्यत् किमपि न लभ्यते येषां तद्मात्रं न येषां शरीररक्षणस्य हैबिट् नास्ति तान् दृष्ट्वा अस्माकं क्रिटिकलि अपि बुद्धिः गता तं पश्यतु एषः शुद्धः नास्ति एषः शुद्धः नास्ति केषाञ्चित् स्वभावं मम बन्धुषु एकः अस्ति 10 निमेषेषु एकवारं हस्तं प्रक्षालयन् भवति गृहे एव भवति किमर्थं हस्तं प्रक्षालयन् भवति एक मानसिक एक अस्वस्थता अहं शुद्धः एव अस्मि वा एक स्वभावः हस्तं प्रक्षालयन्तः भवन्ति अथवा किमपि स्पृश्यति चेत् संशयः अथवा केचन शरीरस्य संरक्षणं कथं योगासनं सर्वं कृत्वा सम्यक् शरीरं वयं रक्षामः इति चिन्तयतु किमपि एक एक्सिडेंट जातं केचन स्वयम् आत्मानं बहु बलिष्ठं चिन्तयन्ति आजीवनम् अनन्तरं शयनमेव तदनन्तरं योगासनं कर्तुं न शक्यते केचन सन्ति किल न्याचुरोपति इति एतदस्ति न्याचुरोपति सर्वं खादित्वा वस्तुतः न्याचुरोपति जनाः एव विद्यमानेषु अतीव कास्ट्लि जनाः ते गृहे सन्ति चेत् अस्माकं बड्जेट् अधिकं भवति ते सामान्य तण्डुलं न खादन्ति केरला रैस् आवश्यकम् 1 किलो 80 रूप्यकाणि तादृशं सर्वं शरीरस्य सम्यक् पोषणं कृत्वा पालयित्वापि अन्ते वयं रक्षितुं न शक्नुमः प्रयोजनं नास्ति कारणम् एतस्य नाम आधिदैविकतापः आधिदैविकम् आधिभौतिकम् आध्यात्मिकम् इति वदामः तत्र अन्तिममस्ति एष कर्मणः अन्तिमं मोस्ट् अनप्रेडिक्टेबल अस्ति अस्तु तर्हि ततः कथं रक्षणं प्राप्नोति यतः सः तापः अज्ञातस्थानतः प्राप्यमाणः अस्ति तत्र भवतः किमपि शास्त्रं कार्याय न भवति किमपि सैन्स् तत्र कार्यं न करोति अनन्तरं वदन्ति सर्वम् ईश्वरस्य हस्ते शयनं कृतवान् चेत् अनन्तरं वदति एव्रिथिङ्ग् इस् इन् गाड्स् हैण्ड् वयं यद्यत् करणीयं सर्वं कृतवन्तः इति वैद्याः अपि वदन्ति अतः सर्वं परित्यज्य सर्वं क्षिप्त्वा आत्मैकशरणो मुनिः इति भागवते वदति व्रतं स आस्थितो मौनम् आत्मैकशरणो मुनिः यथा गंगातीरे यतयः सन्यासिनः तादृशाः आसन् ते अनावश्यकं किमपि भाषणं वार्तालापं मा करोतु अनावश्यक कार्येषु प्रवृत्तिः मास्तु आत्मनः शरणागतिं करोतु स्वस्मिन्नेव लयं प्राप्नोतु किमपि नास्ति प्रपञ्चः अपि नास्ति शरीरमपि नास्ति प्रपञ्च वस्तूनि अपि न सन्ति उलगमुम इल्लै उलगपत्रुள்ள लौकिकं तानुम इल्लैये अहम् अध्यात्मपुरुषः एते सर्वे लौकिकाः जनाः इत्यपि मा पश्यतु इति वदति I am very spiritual person these are worldly people एवं सर्वमपि दर्शनं मा करोतु इति पार्वतीं दृष्ट्वा शिवः उपदिशति तादृशं दर्शनमपि न युज्यते यतः अत्र कोऽपि लौकिकः नास्ति यतः तत्र लोकः एव नास्ति लौकिकः जनोपि नास्ति केवलम् आत्मा अस्ति सद्वस्तुनि
प्राप्त तदात्म भावा निष्ठा। यदा तत्र सद्वस्तुनि निष्ठा भवति, इतर विषयाः भवन्ति अथवा भवेयुः, अतद्वस्तु अन्तः कदाचित् आगच्छत् भवति, तस्य निषेधः एव। कथम् आगच्छति? पञ्चभिः इन्द्रियैरपि विषयाः अन्तः प्रविशन्तः एव भवन्ति। अन्तः विद्यमाने समुद्रे ते विषयाः सर्वे आगत्य लयं प्राप्नुवन्तः भवन्ति। आपूर्यमाणम् अचलप्रतिष्ठं समुद्रम् आपः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। स्थितप्रज्ञस्य का भाषा इति अर्जुनः यदा पृष्टवान्, कृष्णस्य उत्तरं सः शान्तिमाप्नोति। शान्तिः एव स्थितप्रज्ञत्वं, विचलनरहिता शान्तिः। पञ्चभिः इन्द्रियैरपि प्रेर्यमाणः पीड्यमानः तदेव वदति पञ्जाब् इति, तिरुवय्यारु। तत्रत्य ईश्वरस्य नाम अपि पञ्जाबगेशन्, पञ्चानां नदीनां नियन्त्रकः सः, स्वस्मिन्नेव गिलकः। पञ्चभिरपि इन्द्रियैः वस्तुतया किमपि किमपि सजेशन् अन्तः आगच्छदेव अस्ति। नेत्रेण किमपि पश्यामः, कर्णाभ्यां किमपि शृणुमः, किमपि किमपि जानीमः, इन्फर्मेशन् आगच्छदस्ति to tell you that something other than the self exists. तदर्थमेव सर्वाणि इन्द्रियाणि स्थापितानि। आत्मानं विहाय अन्ये विषयाः सन्ति इति बोधनमेव एतेषाम् इन्द्रियाणां कार्यम्। अप्पर् स्वामी एकं देवारम् अस्ति, वளைத்து நின்று ஐவர் கள்வர் வந்தனை நடுங்கச் செய்ய தளைத்து வைத்து உலையை ஏற்றி கடல் எரி மடுத்த நீரில் திளைத்து நின்று ஆடுகின்ற ஆமை போல் தெளிவிலாதேன் இளைத்து நின்று ஆடுகின்றேன் என் செய்வான் தோன்றினேனே। अप्पर् स्वामी देवारं सः वदति, पञ्चचोराः किं कृतवन्तः इत्युक्ते, एकं कूर्मम्, आमै एकं कूर्मं गृहीत्वा एक बृहत् पात्रं, तस्मिन् पात्रे स्थापयित्वा जलेन पात्रं पूरितवन्तः, अधः सम्यक् चुल्लिं ज्वालितवन्तः, तदुपरि एकां बृहत् स्थालिकां स्थापयित्वा बृहत् शिलाखण्डेन कीलितवन्तः। कूर्मस्य इदानीं महान् आनन्दः, जले आनन्देन कूर्मः एवं प्लवते, यतः एते पञ्चजनाः कीदृश उत्तमाः सन्ति। अहं बहिः बहु कष्टम् अनुभवन् आसम्, मां स्वीकृत्य अस्मिन् शीतलजले मां स्थापितवन्तः, कीदृश उपकारम् एते कृतवन्तः। किञ्चित् काल अनन्तरं यदा जलस्य क्वथनं भवति तदा जानाति एषा का अस्माकं गतिः। अतः एतं जीवं गृहीत्वा स्थापयित्वा अहङ्कारः इति महाशिलाखण्डम् उपरि स्थापयित्वा बन्धनं कृत्वा स्थापितमस्ति। भयं मास्तु। अतः पञ्चभ्यः अपि इन्द्रियेभ्यः विमुक्तः भूत्वा स्वरूपनिष्ठतां प्राप्तुं विद्यमानं तज्ज्ञानमेव सद्दर्शनम् इति नाम। सद्वस्तुनः दर्शनं। सत् इत्युक्ते सत्ता, एक्सिस्टेन्स्, बोधः, अस्तित्वं, शिवं, तदेव अस्माकं वास्तविकं स्वरूपमस्ति, स्वाभाविकी अवस्थितिः। प्रयत्नेन प्राप्तव्यं वस्तु न तत्, श्रवणमात्रेण अङ्गीकर्तव्यं तत्। श्रवणमात्रेण तदस्ति इति अस्माभिः अङ्गीकरणीयम्। तदात्मभावा निष्ठा प्राप्यते। तदिति कथनसमये एव एषः उपविशति। तत्रात्मत्वं दृढीकुर्वन् अहमादिषु संत्यजन्, तत्र आत्मत्वं तदेव अहम् इति ज्ञात्वा सः शरीर अभिमानं त्यजति, तस्य ऐडेन्टिटी त्यजति। एतत् वस्तुतया अस्माभिः मनन निदिध्यासन समये करणीयम् एकं कार्यम्। श्रवणं मात्रं कृत्वा गच्छामः चेत् पर्याप्तं न, मननं कृत्वा तस्य अन्तः निर्मथनं करणीयम्। तस्मिन् सद्वस्तुनि विद्यमाना निष्ठैव सद्दर्शनम्। अन्यथा वयम् उपनिषत् अपि वदति, कर्मानुष्ठानं कुर्मः, उपासनां कुर्मः, जपं कुर्मः, भवन्तु सद्दर्शन साधनानि। तानि साधनानि किं कुर्वन्ति? अग्निकार्यम्। एतत् सर्वं किमर्थं वर्णितं? चित्तशुद्धिं प्रयच्छन्ति,
कर्माणि निष्काम्यतया क्रियन्ते चेत् चित्तशुद्धिः सम्भवति। उपासना कारणेन चित्तं शुद्धं भवति, भाव संशुद्धिं ददाति। तेन चित्तं शुद्धं भवति चेत् यथा नेत्रं स्पष्टतया आकाशे विद्यमानं सूर्यं पश्यति, तथा हृदयम् आत्मवस्तुनः साक्षात् अपरोक्षतया दर्शनं करोति। यर्हि अब्जनाभ चरणेषणया उरुभक्त्या, अत्र भागवतं चरणेषणा इति एकशब्दस्य प्रयोगं करोति। वयं जानीमः एषणाः काः? पुत्रेषणा, वित्तेषणा, दारैषणा, लोकेषणा इत्यादिकं वदन्ति। पुत्रस्य विषये अटैचमेंट, वित्तस्य विषये धने विद्यमान रागः, लोक विषये विद्यमान अटैचमेंट। एवं प्रकारेण भगवत विषये विद्यमान अटैचमेंट, भगवद् भक्तिः उपासना इत्यागतं चेत् चरणेषणया उरुभक्त्या, उरुभक्तिः इत्युक्ते केवलं सामान्यतया विद्यमान पिसु पिसु इति विद्यमान ज्ञानं न, उरुभक्तिः, दृढभक्तिः, प्रबला भक्तिः, तादृशयुक्तः सः चेतोमलं विधमेत्। आन्तरिकाः दोषाः सर्वेपि निवृत्ताः भवन्ति, चित्तं शुद्धं भवति। ततोपि उपरि भगवत्कृपा किं करोति? सत्संगं ददाति, आत्मतत्त्वश्रवण भाग्यं प्रददाति। तदा हृदये तद्वस्तु साक्षात् अपरोक्ष रूपेण, स्फटिक रूपेण दृश्यते। भक्तिः चित्तशुद्धिं प्रदाय बुद्धिं शुद्धां कृत्वा विद्यमानस्य सद्वस्तुनः दर्शनस्य सौष्ठवं प्रददाति। नित्यसिद्धस्य वस्तुनः उपरि श्रद्धा जागृता भवति, तदेव तत् दर्शनं। दर्शनं नाम किं? वयं सामान्यतया दर्शनम् इति वदामः। दर्शनम् इत्युक्ते किम्? अनुभवः। अनुभवः नाम ज्ञानं, ज्ञानमेव अनुभवः। आत्मनः स्वरूपमेव अनुभवः, अनुभवः आत्मनः स्वरूपम्। यतः आत्मा अनुभूयते तस्य रेकग्निशन् वयं कुर्मः। तत्समये अनुभवः नित्यसिद्धः भवति, अनुभवः स्वाभाविको भवति। तस्मिन् स्वाभाविके अनुभवे निष्ठा एव सन्निष्ठा। निष्ठा इत्युक्ते यदा कदाचित् आगता गता इति न, एकं दिनं यदा कदापि कस्मिंश्चित् समये कस्मिंश्चित् कार्ये एकं ग्लिम्स् आगतं पुनः गतम् इति न, कदाचित् श्रवणसन्दर्भे आगता इत्यपि न, तादृशं मात्रं भवति चेत् ज्ञानस्य वीर्यं न भवति। जीवने अनात्मविषयाः यदा आगत्य अस्माकम् अभिभवं कुर्वन्ति, कष्टानि आगत्य अस्मान् पीडयन्ति, तदानीं वयम् अनुभवामः कथं यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। स एव योगः नाम। कष्टेषु सत्सु अपि विचलनं विना भवितव्यम् इत्युक्ते तत्र स्थितः भवेत् सः। तत्प्राप्तिपर्यन्तं सद्दर्शननिष्ठा न प्राप्ता, सा निष्ठा एव साक्षात्कारः। उपनिषत् बोधयति इति एतद् आत्मतत्त्वमेव वारं वारं भिन्न भिन्नैः शब्दैः बोधयति। सा एव मुक्तपुरुषस्य स्थितिः। तस्यां स्थितौ एव सः कंप्लीटली फ्री भवति, स्वतंत्रो भवति, परमां शान्तिं प्राप्नोति। अतः सः प्रपञ्चानुभवः अस्माकं सर्वेषामपि अस्ति। एतत् मन्दं मन्दम् अस्मान् विचारं प्रति नयति। अस्माभिः विचारः करणीयः। उपनिषद् अध्ययनस्य प्रयोजनम् अस्माभिः विचारः करणीयः। उपनिषद् बहु स्पष्टतया एव सर्वत्र सूचयति, विचारं प्रति अस्मान् प्रवर्तयति। अन्यत् किमपि लक्ष्यं नास्ति उपनिषदः। विचाराणां प्रतिबन्धं निवार्य अस्माभिः द्रष्टव्यम्। एषः प्रपञ्चानुभवः अस्माकं सर्वेषामपि अस्ति। प्रपञ्चानुभवः कथं भवति? द्वैतरूपेण एव भवति, द्वन्द्वं। सैन्स् मध्ये, फिजिक्स् मध्येपि अन्ते एतद् द्वयम् आगत्य तिष्ठति, अवशिष्टं भवति।
तत्र एकम् अन्यस्य आश्रयं करोति, अन्यत् एतस्य आश्रयं करोति। अन्योन्याश्रयदोषः इति शास्त्रे वदति खलु। उन्मत्तः भवति, विवाहं कारयति चेत् उन्मादः गच्छति वा इति प्रश्नः। अथवा उन्मादः निवृत्तः भवति चेदेव विवाहः भवति। एवम् एकम् एकस्य आश्रयं करोति। तत्र पुराणकथायाम् एक विनोदकथां वदति। शिवपार्वत्योः विवाहः। विवाहे ब्रह्मदेवः एव वद्यः, पुरोहितः। सः पृच्छति, पितुः नाम वदतु। शिवं, परमशिवं पृच्छति। सः वदति, मम पितुः नाम ब्रह्मा इति। अस्तु, विनोदेन वदति। तस्य पितुः नाम किं? तस्य पितुः नाम नारायणः। तस्य पितुः नाम किं? तस्य पितुः नाम शिवः। एवमेव एतत् चक्रम् आगच्छति। ब्रह्मा, विष्णुः, शिवः। सृष्टि, स्थिति, संहारः। सृष्टितः स्थितिः, स्थितितः संहारः, संहारतः पुनः सृष्टिः। एवम् एतत् चक्रं प्रवर्तते। एकम् अन्यस्य आश्रयं कुर्वत् अस्ति। एकम् अन्यत् त्यक्त्वा न तिष्ठति। अन्योन्याश्रय दोषः। तस्यैव वयं वदामः द्वन्द्वम् इति वदामः। जीवनं पूर्णमपि अस्माकं द्वन्द्वमेव भवति। मया एवम् इंजिनियरिंग पठनीयं वा, डॉक्टर निमित्तं पठनीयं वा, मया तद् करणीयं वा, एतत् करणीयं वा, मया तथा भवितव्यं वा, एवं भवितव्यं वा, मया IT मध्ये भवितव्यं वा, मया वैज्ञानिना भवितव्यं वा, एवं सर्वेषां सर्वत्र द्वन्द्वः। एकः कार्यक्रमः चेत् मया अत्र उपवेष्टव्यं वा, अत्र उपवेष्टव्यं वा, एकत्रैव उपविशामि इति निश्चयं करोति चेत् चिन्ता नास्ति। मया तद् यन्त्रं स्वीकरणीयं वा, एतद् यन्त्रं स्वीकरणीयं वा। यदा एकत्वनिश्चयः भवति तदा बुद्धिः कार्यं न करोति। वयं सूपर् मार्केट् गच्छामः, 100 वस्तूनि भवन्ति। एषः स्यूतः स्वीकरणीयः वा, सः स्यूतः स्वीकरणीयः वा इति संशयः। यदा द्वन्द्वं भवति तदा थिङ्किङ्ग् अपि भवति किल। योगः, वेदान्तोऽपि योगः एव। ज्ञानयोगः, कर्मयोगः, भक्तियोगः, राजयोगः। योगः इति पदस्य अर्थः कः इत्युक्ते पतञ्जलिः वदति स्वरूपे अवस्थानम्। तदा तत्र स्वरूप अवस्थान रूपस्य एकत्वस्य प्रतिबन्धरूपेण यः अस्ति तस्य निवृत्तिः अस्माभिः करणीया। तत्रत्या प्रक्रिया, तस्य उत्तमा प्रक्रिया एव अद्वैतज्ञानम्। अद्वयम्, द्वयमेव न, एकमेवाद्वितीयम्, न इह नाना अस्ति किञ्चन। सर्वः मोहः किं करोति? किं करोति? अविद्या। अविद्या इत्युक्ते किं? चिन्ता। चिन्ता भवति चेत् ततः कामः। अविद्या किं रूपेण अस्ति? कामरूपेण अस्ति। तद्विषये वयं चिन्तनं कुर्मः, स एव कामः। अनन्तरं पुनः ततः कर्म। कर्म करोति चेत् किं भवति? ततः काश्चन वासनाः आगच्छन्ति, अनुभवाः भवन्ति, सेन्सेशन्स् भवन्ति, इंटेलेक्चुअलाइजेशन वयं कुर्मः, फीलिंग एतत् सर्वं भवति। तत्सर्वं पुनः रेजिस्टर् भूत्वा अविद्यायाः एक सोर्स भवति। पुनः कर्म, पुनः अविद्या, पुनः कामः। एवं एकं चक्रम्। अविद्या काम कर्म, अविद्या काम कर्म इति एतस्मात् चक्रात् बहिः पतनं महाकष्टकरं कार्यम्। तदा एतस्य सर्वस्य किं नाम? द्वन्द्वम् इति नाम। द्वन्द्वानि सर्वदा भवन्तं चिन्तनाय प्रेरयन्ति। पुरुषः महिला, उदाहरणार्थम् एतदेक द्वन्द्वं। भागवतं वदति एतद् द्वन्द्वम् ईश्वरेण निर्मितः कश्चन विकल्पः। शीतम् उष्णं तत्सर्वं वयम् अनन्तरम् आगच्छामः। सुखं दुःखं तदपि अनन्तरं। पुरुषः महिला इति मिथुनमपि द्वन्द्वमेव। विवाहः करणीयः वा न करणीयः वा? एकः विवाहः करणीयः वा न करणीयः वा इति चिन्तयन् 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 दृष्टवान्, तस्य वयः 65 अभवत्। एतावन्ति वर्षाणि सः चिन्तां कृत्वा विवाहः करणीयः वा न वा इति द्वन्द्वम् अनुभूय जीवनं समापितवान्। पुरुषः महिला
एतदेकं द्वन्द्वमेव। प्रकृत्या विद्यमानद्वन्द्वानि सर्वाणि एव शीतम् उष्णं सर्वं। भागवतं वदन्ति सर्वे किमर्थं विरक्ताः भूत्वा गच्छन्ति प्रव्रजन्ति अकृतोद्वाहाः परं वैराग्यम् आश्रिताः। पुरुषः महिला इति द्वन्द्वे एकम् अन्यस्य आश्रयं करोति, अन्यः अन्यस्य आश्रयं करोति। भागवते एकः श्लोकः द्रष्टुं शक्यः। पुंसः स्त्रिया मिथुनी भावम् एतं तयोर्मिथः हृदय ग्रन्थिमाहुः। ततः बहवः व्यवहाराः। शान्त्या भवितव्यम् इत्युक्ते द्वयमस्ति चेत् न साध्यम्। आत्मरूपेण अस्ति चेदेव साध्यम्। अन्यत्वं भवति चेत् शान्तिः गच्छति। एकगृहे पतिः पत्नी इति जीवति चेत् कदापि स्वस्थता न भवति। आत्मरूपेण भवति चेदेव स्वस्थता। अन्यं विना द्वन्द्वं विना भवति चेत् तद् कस्मिन्नपि आश्रमे तद् सम्यक्। एवं न भवति चेत् किं भवति? तयोर्मध्ये हृदयग्रन्थिः भवति। यत्किमपि उत्तमकार्यं कर्तुं पत्नी न त्यजति इति पतिः कंप्लेंट करोति, पतिः न त्यजति इति पत्नी अस्माकं कार्ये वदन्ति मम पतिः न अङ्गीकारं करोति, मम पत्नी न इच्छति। द्वयोः मध्ये परस्परं हृदयग्रन्थिः। सा तस्य बन्धनं करोति, सः तस्याः बन्धनं करोति। किमर्थम् एवं भवति? तत्र द्वन्द्वम् अस्ति इति कारणेन द्वौ अपि परस्परं बन्धनं कृत्वा उपरि द्वौ अपि न गच्छतः। द्वौ अपि द्वयोः पादौ अपि शृङ्खलया बद्धौ कृत्वा अत्रैव उपविशतः। केनापि प्रकारेण एक डिस्ट्राक्षन्, एक डिस्टर्बेन्स् जायमानं भवति। अतः एषः पुरुषः महिला इति प्रकृतिः। एवं सर्वं भवितुं न शक्यते। एतत् सर्वं कदाचित् जनाः वदन्ति एतत् सर्वं बहु अधिकमस्ति। वस्तुतया शास्त्रेषु साधकानां विषये वदन्ति ब्रह्मचारिणां कृते कठिनाः नियमाः सन्ति। महिलायाः चित्रं न द्रष्टव्यम्। महिलायाः कुत्रापि पाञ्चालिका अस्ति चेत् तद् पादेन पतिता अस्ति चेदपि तद् पादेन न स्पृष्टव्यम्। एतद् एक अब्सेशन् प्रति न गच्छेत्, किन्तु तस्य उपेक्षां कृत्वा जीवति चेत् तस्य विपरीतफलमपि वयम् इदानीं कियत् अधः आगतम् इति वयं पश्यामः। किमपि एक लघु अस्ति, एक मोबैल् अस्ति चेदपि तस्य कियत् पवर् अस्ति इति पश्यतु। अस्माकं चित्तस्य आकर्षणं कियत् करोति, तस्य शक्तिं दर्शयति, तस्य पवर् दर्शयति, तस्यापि शक्तिः अस्ति। रिलेशन्शिप् अस्ति चेत् तद् तस्य प्रकृतिं दर्शयति। अतः तत्र सर्वत्र गत्वा भवतः मनः मा स्थापयतु, चित्तम् आत्मनि स्थापयतु। भगवान् कृष्णः 16,000 महिलायुक्तः कृष्णः उद्धवं वदति त्वं बदरिकाश्रमं गच्छ। स वदति, तत्र श्लोकं वयं पश्यामः, स्त्रीणां स्त्रीसङ्गिनां सङ्गं त्यक्त्वा दूरतः आत्मवान् क्षमी विविक्त आसीनः चिन्तयेन् माम् अतन्द्रितः। स्त्रीणां तथा स्त्रीभिः सह येषां सङ्गः अस्ति तादृशानां दूरे स्थापनं करणीयं, तदा एव क्षेमं प्राप्नोति भवान्। एतत् साधकानां कृते विद्यमानं कार्यं। नो चेत् भवतः किमपि डिस्टर्बेन्स् भवत्येव। किं वयः उद्धवस्य? 120 वयः। तं दृष्ट्वा भगवान् कृष्णः वदति, क्षमी विविक्त आसीनः एकान्ते भूत्वा आत्मध्यानं करोतु। अत्र पुनः एक श्लोकं दर्शयतु भगिनि। न तथा अस्य भवेत् क्लेशः संगो वा अन्यप्रसंगतः योषित् संगात् यथा पुंसः यथा तत्संगी संगतः। अस्य क्लेशः अन्य किमपि कारणेन न भवति। योषित् संगात् स्त्री संग कारणेन अथवा तत्संगी संगतः, ये तत्संगे सन्ति तेषां संग कारणेन अपि भवति। एतत् सर्वं प्राक्टिकल टिड्बिट्स् साधकानां कृते।
एकस्य साधकस्य एतावत् जीवने सफरिंग अन्य कस्माच्चिदपि न भवति। स्त्री संगात तथा स्त्रिया सह संगं कुर्वतः कांटेक्ट कारणतः वस्तुतः तत्र सर्वत्र किंचित् अस्माकं कॉमन सेंस उपयोगः करणीयः। तेनैव ज्ञायते केषाञ्चित् जनानां स्वभावः, एटिट्यूड, एतत् सर्वमपि तान् सर्वान् पश्यामः चेदेव वयं ज्ञातुं शक्नुमः तेषां व्यवहाररीतिं, तेषां स्वभावं। तादृशवासनायुक्तः रामकृष्णपरमहंसः अस्मिन् विषये बहु सेन्सिटिव् आसीत्। तादृश संस्कारयुक्ताः तस्य समीपम् आगच्छन्ति चेदपि सः तान् तान् स्प्रष्टुं न शक्नोति। सः ये तादृश संस्कारवासनायुक्ताः सन्ति तेषां संपर्कं सः न इच्छति। अतः वदति शास्त्रं तादृश संपर्कयुक्तान् भवान् दूरे स्थापयतु। केवलं स्त्रीणां समीपतः इति न, तादृश एटिट्यूड् युक्तः पुरुषः अस्ति चेदपि तं समीपमेव मा आनयतु। यतः that can have an impact on you. एतत् सर्वमपि किं द्वन्द्वम्। कपिलः देवहूतिं भागवते यदा वदति तदा सः वदति पत्नी इति मात्रं न, पतिः इति यः सृष्टः सोऽपि एक देवमाया, सोऽपि एकः विकल्पः। अतः अस्माकं पूर्वजाः किं कृतवन्तः, अस्माकं ऋषयः इत्युक्ते धर्ममार्गेण सर्वं भवेत् इति उक्तवन्तः। पतिः इत्युक्ते परमेश्वर स्वरूपतया द्रष्टव्यः, पत्नी इत्युक्ते सा देवी स्वरूपेण द्रष्टव्या। एतत् सर्वमपि आत्मस्वरूपतया पश्यतु, आत्मतः अन्यरूपेण मा पश्यतु। पुरुषः महिला, हस्बैंड वाइफ इति न सतिः, सति पति इत्येव वदति। इदानीम् एतत् सर्वं बहु इमेजिनेशन् निमित्तं विद्यमानानि कार्याणि एव, अस्माकं ध्यानाकर्षणं कुर्वन्ति इति कार्याणि एव। यतः द्वन्द्वेषु कदापि स्वस्थता न भवति। भवान् अहम् इति कदापि स्वस्थतया भवितुं न शक्नुमः। अहं मम स्वरूपेण एव स्वस्थतया भवितुं शक्नोमि। यदा अन्यः अस्ति तदा स्वस्थता न भवति। त्वम् अहं च स्वस्थतया न भवितुं शक्यते। पत्नी आत्मरूपेण, पुत्रः आत्मरूपेण, सर्वमपि दारा गृहं धन आगार सुत सर्ववस्तुषु आत्मैकदर्शननिष्ठता। याज्ञिकविषयेषु अपि वदन्ति, यज्ञं यदा कुर्वन्ति यज्ञपात्रं, सृक् स्रवादिकं, ग्रह अतिग्रहादिकं, अग्निकुण्डम्, अग्निः इत्येतत् सर्वमपि ब्रह्मैव। ब्रह्मार्पणं, ब्रह्महविः, ब्रह्माग्नौ ब्रह्मणाहुतं, ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। एवं दर्शनेन यज्ञः पूर्णः भवति। ब्रह्म दृष्टं समं भवेत्, स एव तस्य अर्थः। ब्रह्म इति पश्यति चेत् समं, चित्ते विकल्प राहित्यं भवति। नो चेत् किं भवति, व्यवहारे सर्वत्र विकल्पः भवति। अतएव रामकृष्णपरमहंसः शारदा मातरं षोडशी रूपेण पूजितवान्। तत्र अन्य एकं सैड् अपि वदामि। गृहस्थाश्रमे यः सः कथं देवी रूपेण पूजितवान् इत्युक्ते तौ द्वौ अपि पतिपत्नी रूपेण एव न जीवितवन्तौ। सापि तं परमेश्वर रूपतया एव दृष्टवती, रामकृष्णः अपि शारदा मातरं देवी रूपेण एव दृष्टवान्। किन्तु एवं एकं जीवनं विना सती पति इति रूपेण जीवित्वापि एकनाथ महाराज सदृश जनाः ज्ञानैकनिष्ठाः आसन्। किमपि हृदय ग्रन्थिः भवति। केचन जनाः किं कुर्वन्ति, वयं रामकृष्ण शारदा देवी इत्युक्त्वा विवाहं कुर्वन्ति, किन्तु अपत्यानि न कुर्वन्ति, कुटुम्बः मास्तु इति जीवन्ति। रामकृष्ण शारदा इव जीवतः वा इति पश्यति चेत्, एवं क्वश्चन करोति चेत् हृदयतः वयं वक्तुं न शक्नुमः। असूया भवति, ईर्ष्या भवति, सर्वे विधाः स्वभावाः अपि भवन्ति।
वस्तुतः प्राक्टिकली स्पिरिचुअल जीवनम् इत्येकं बहु एक्स्प्लोर करणीयम् एकं कार्यमस्ति। बहूनि पुस्तकानि पठित्वा कदाचित् जनाः भ्रमं प्राप्नुवन्ति। अस्माकं ज्येष्ठाः यथा वदन्ति तथा जीवनं कुर्मः चेत्, ज्येष्ठानां वचनानुसारं जीवनं कुर्मः चेत् पर्याप्तं, सर्वं सम्यक् भवति। अथवा शास्त्रं प्रमाणम् इति वदन्ति, तद् विना एतत् पुस्तकं पठित्वा तत् पुस्तकं पठित्वा विद्यमान भ्रमकारणेन एतत् सर्वं सम्भवति। अतः तादृश आत्मदर्शनेन गृहस्थाश्रमे, केवलं गृहस्थाश्रमे इति न, युद्धभूमौ अपि भगवान् अर्जुनं वदति ज्ञाननिष्ठायां भूत्वा युद्धं करोतु इति। तत् कथं ज्ञाननिष्ठायां भूत्वा युद्धं कर्तुं शक्यते? प्राक्टिकली एकवारं पृष्ट्वा पश्यतु, कर्णेन सह युद्धम्, एषः कथं भवान् आत्मा अस्ति, अहं बाणप्रयोगं करोमि इति शक्यते वा? तत्र एक गीताश्लोकः दर्शितः अस्ति, यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। यस्य नाहङ्कृतो भावः, यस्य अहङ्कृतः भावः नास्ति, अहङ्कारः नास्ति। द्वितीयं यस्य बुद्धिः तत्र गत्वा लिप्ता न भवति, तादृशस्य जनस्य कृते सः यदि समग्रस्य लोकस्य संहारं कुर्यात् चेदपि सः किमपि न करोति। यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। एवं पश्यामः चेत् महाभारतं बहु विचित्रं भवति। अर्जुनः जयद्रथस्य वधं कर्तुं गच्छन् एकदिने मात्रम् अक्षौहिणी सेना जनान् मारितवान्। इदानीम् एकस्य जनस्य मारणम् इच्छति चेदपि मर्डर् अटेम्प्ट् इति उक्त्वा भवन्तं कारागृहे स्थापयन्ति। एटिट्यूड् अस्ति। मिलिटरी मध्ये यः कोऽपि यं कमपि शूट् करोति चेत् कम्प्लेण्ट् एव नास्ति। कुत्र भेदः? भावे एव भेदः अस्ति। अतः ज्ञाननिष्ठायां भव। कर्म कदाचित् घोर प्रारब्धं चेदपि अर्जुनस्य कीदृशम् एकं प्रारब्धम् आसीत्, अस्माकं तथा किमपि नास्ति। एक लघुकुटुम्बम् अस्ति, तस्य परिपालनं करणीयं, किञ्चित् संस्कृतकार्यम् अस्माभिः करणीयमस्ति, तावदेव अस्ति। तत्र चेत् किमपि कर्तुं न शक्यते, ततः बहिर्गन्तुं न शक्यते, धावनं कर्तुं न शक्यते। एवमेव कृष्णस्य प्रारब्धं पश्यति चेत् अतिघोरं प्रारब्धं कृष्णस्य, मातुलः एव मारणीयः इति स्थितिः। कीदृशानि कष्टानि आगतानि इत्युक्ते एवमेव भवितव्यम् इति ऐडियल् एकं स्वीकृत्यापि जीवितुं न शक्यते। एवम् अस्माकं जीवनेपि द्वन्द्वानि आगत्य तरङ्गायन्ते। सुखं दुःखं, शैत्यम् उष्णं, धर्मः अधर्मः, एतत् सर्वमपि द्वन्द्वं कान्फ्लिक्ट् क्रियेट् करोति, इन्वाल्व् कारयत् भवति। इतः कथं एस्केप् करणीयं? सर्वाणि द्वन्द्वानि भवन्तु, तेषां मध्ये निस्सङ्गरूपेण अस्माभिः कथं भवितव्यं, शीतोष्णम् एतत् सर्वं कथं सोढव्यं, सुखदुःखे सोढव्ये इति गीतायाम् उक्तमस्ति, किन्तु उपनिषदि तावद् उक्तं नास्ति। किन्तु मनुष्यम् एकं पश्यामः चेत् स एकः एव एक विचित्रप्राणी अस्ति। कुत्रापि शैत्यप्रदेशं गच्छेत् चेत् एक स्वेटर् धरति, अथवा स्पेस् गत्वा एक आक्सिजन् सिलिण्डर् धृत्वा जीवनं करोति। यं कमपि एकं सर्पं चेन्नैनगरं स्वीकृत्य शीतलस्थाने स्थापयितु, सः मरणं प्राप्नोति। मनुष्यः एव विकृतिं करोति, विपरीतं कार्यं सर्वं मनुष्यस्य एव भवति। शीतोष्णम् एक दृष्टान्तः। किन्तु वयं किं कुर्मः? समस्या अस्ति चेत् समस्यानां कथञ्चित् यावत् शक्यं परिहारं कुर्मः। किञ्चित् कालपूर्वपर्यन्तम् इदानीं व्यजनस्य उपयोगं वयम् इदानीं कुर्वन्तः स्मः, तदपि लग्जुरी आसीत्। चेन्नै सदृशनगरेषु इदानीं एसि अपि सर्वसाधारणरूपेण अभवत्। एवमस्ति, यावत् शक्यं वयं परिहारं कुर्मः। सुखदुःखविषयेपि यावत् शक्यं परिहारं करोतु। शक्तिमतिरिच्य गच्छति चेत् इदानीं वस्तुतः अस्माकं डीलिङ्ग् कुत्र इत्युक्ते सुखदुःखविषये एव। यतः शीतोष्णं बाह्यं तत् ईश्वरस्य डिपार्ट्मेण्ट्। सुखदुःखादिकं तु प्रारब्धवेगवशात्
वयं किं कुर्मः सर्वं मम मम इति अहङ्कारवशात् वयं स्वीकुर्मः भगवान् वदति तादृशं यः स्वीकरोति तं गत्वा गृह्णातु यतः बाह्य सुख दुःखम् अपरिवर्त्यमस्ति इदानीं चिन्तयतु कोऽपि मृतवान् कोऽपि मरणं प्राप्तवान् वयं किं कर्तुं शक्नुमः अस्माभिः अङ्गीकरणीयमेव अन्यमार्गः नास्ति तत् रिट्रीव् कर्तुं न शक्यते तत् बैक् प्रति न आगच्छति एकः रमणभगवतः समीपं रुदन् आगतवान् तस्य पत्नी अल्पवयः एव तस्य पत्नी दिवङ्गता स बहु दुःखेन आगत्य रोदनं करोति तदा भगवान् तं वदति पश्यतु वेदः अपि वदति पत्नी इत्युक्ते स्वस्य अर्धभागः अस्ति वेदं वदति भगवान् आत्मनः अर्धं पत्नी इति पत्न्याः वियोगकारणेन वेदना भवति दुःखं भवति किन्तु सा कुत्र गता सा भवतः अन्यरूपेण अस्ति वा तदुक्त्वा भगवान् एक युक्तिमपि वदति चिन्तयतु भवान् अस्मिन् प्रकोष्ठे इदानीम् अस्ति सा अन्यस्मिन् एकस्मिन् प्रकोष्ठे अस्ति भवान् तां न पश्यति इदानीन्तनस्थितेः तस्याः स्थितेः मध्ये कः भेदः भवतः चिन्तनमेव अस्ति सा तत्र अस्ति इति भवान् चिन्तयन्नेव अस्ति अन्य प्रकोष्ठे अस्ति एतदपि एकं चिन्तनमेव किल पुरातनकाले महाभारते इत्यादिषु अथवा इदानीं जनाः वदन्ति मरणानन्तरं स्वर्गं गच्छन्ति तद् एकं चिन्तनं मम पितामहः मृतः सः इदानीं स्वर्गे अस्ति इति एकं चिन्तनं मुस्लिं जनाः सर्वं कुर्वन्ति खलु यदा मोहम्मद नबी उक्तवान् इदानीं भवन्तः युद्धं कुर्वन्ति चेत् स्वर्गं गत्वा 70 कन्याः प्राप्नुवन्ति तदा 90 वयस्काः वृद्धाः अपि खड्गं स्वीकृत्य आगताः युद्धं कर्तुं कारणं पुनः अस्मिन् जन्मनि कर्तुं किमपि नास्ति तत्र गत्वा वा किमपि प्राप्नुमः एक कण्टिन्यूइङ्ग् एक्सिस्टेन्स् विषये चिन्तनं कृत्वा ते युद्धं कर्तुम् उत्सुकाः जाताः मम परिचितः एकः उक्तवान् सः दुबैतः आगतवान् सः उक्तवान् तस्य मित्रस्य समीपे पृष्टवान् भवन्तः जिहाद् इत्यादिकं सर्वं कुर्वन्ति एतत् कियत् लाजिकली अङ्गीकर्तुं शक्यते चिन्तयतु भवन्तः वदन्ति 70 कन्याः भवन्तः प्राप्नुवन्ति तत्र गच्छन्ति चेत् एतत् सर्वं कथं साध्यं सः उक्तवान् भवान् यद् वदति तदपि अपीलिङ्ग् एव अस्ति बट् सपोज् इफ् दट् इस् रियल् तद् रियल् अस्ति चेत् अहं लूस् करोमि किल तत्र किमपि एकम् अस्ति इति एकं चिन्तनमेव अस्ति तत्र गच्छति चेत् कन्याः मिलन्ति एवं चिन्तनमेव अस्ति विश्वासः एव अस्ति तस्य विश्वासस्य बलं यदा वर्धते तदा तत् चिन्तनमपि दृढं भवति भगवान् वदति भवतः पत्नी तत्र अस्ति इति चिन्तनमेव खलु इदानीम् अत्र नास्ति खलु एवमेव सा मृतवती इत्यपि एक चिन्तनमेव करोति खलु कुत्र गता सा कदाचित् जीवितकाले वयं परस्परं न पश्यामः कदाचित् सम्भाषणमपि न करोति पति पत्नी पुत्र कदाचित् सम्भाषणमपि न करोति परस्परं तत्र जीवति मरणं प्राप्तं चेत् अनन्तरं ओ गतः इति तापः भवति कः गतः कः अस्ति त्वमेव असि वा इति स्वम् आत्मानं पश्यतु एवं भगवान् वदति भवतः अहङ्कारस्यैव सत्ता नास्ति आत्मवस्तु एव अस्ति एवं सः एकं परिहारं सूचयति तं तस्य मानसिकतापस्य शान्त्यर्थं सर्वाण्यपि द्वन्द्वानि स्वस्मात् भिन्नतया विद्यमानानि द्वन्द्वानि सर्वाणि अपि कुत्र सन्ति अस्माकं चिन्तने एव सन्ति अल्टिमेट्ली बॉडी इस् ए थॉट सुषुप्तौ किमपि नास्ति शरीरं न मनः न बुद्धिः न जागरणम् अभवत् चिन्तनम् आगतं शरीरमपि आगतम् अस्माकं स्वरूपे वस्तुतया किमपि नास्ति उपनिषत् तदेव तत्त्वं बोधयति दूरीभूत अन्यदर्शनः चिन्तनरूपेण एव अन्यं भवन्तम् आवेदयति कथं चिन्तनरूपेण थॉट रूपेण वृत्तिरूपेण एव अतः सर्ववृत्तीनां मूलरूपेण विद्यमाना वृत्तिः एषा अहंकार वृत्तिः இரட்டைகள் முப்புடிகள் என்றும்
ஒன்று பற்றி இருப்பவாம். அவ்வொன்று ஏதென்று கருத்தினில் கண்டால் கழலும் அவை. கண்டாரே உண்மை கண்டார் கலங்காரே காண். யஹ वस्तुतया सत्यं दृष्टवान् सः विचलितः न भवति. कलङ्गदल् इत्युक्ते कः अर्थः? सामान्यतया कलकम् इत्युक्ते वेदना दुःखम् इत्यर्थः. अन्य एकः अर्थः कलकं मिश्रणम्. एकं जलं जले चूर्णं स्थापयति मिश्रणं करोति चेत् मिश्रितं भवति, तदपि कलकम्. अनात्मवस्तु स्वरूपे मिश्रितं भवति चेत् सम्भ्रमः भवति. यः तत् वस्तु दृष्टवान् सः सम्भ्रमं न प्राप्नोति. ही हैज नो टर्बुलेंस. तस्य कन्फ्यूजन एव न भवति. चित्तवृत्तयः अन्तः सन्ति चेत् किं कुर्वन्ति? वर्ल्ड कुर्वन्तः भवन्ति. उन्मै कण्डार कलंगारे काण्. इरट्टैगळ. इरट्टै इत्युक्ते किं? सुखं दुःखं, शीतम् उष्णम्, उत्तमम् अनुत्तमं, द्वन्द्वं पुरुषः महिला. एतत् सर्वम् एषः देवः सः देवः, एतत् मतं तत् मतं, सर्वं समानं भवति चेत् उत्तमम् इति वयं क्रिश्चियन् जनानां धारणा सा एव. लोके विद्यमानाः सर्वे क्रिश्चियन् जनाः भवन्ति चेत् पुनः सर्वं सन्तोषः. अनन्तरं तत्र अन्तः गत्वा पश्यतु, तत्र आर्सी इति सेवेन्त् डे इति वदति, अनन्तरं अन्यत् प्रोटेस्टेण्ट् इति वदति, रोमन् कैथलिक्, एवं भिन्न भिन्न रीत्या तत्रापि आन्तरिकाः भेदाः. यदा वयम् एकम् एकं कर्तुं प्रयत्नं कुर्मः तदा वयं जानीमः तत्रत्यां समस्यां. पुनः पुनः अन्तः आगच्छति समानधर्मः चेदपि श्वश्रु स्मृशा, पुनः एकमेव शरीरं चेदपि मम शरीरे सर्वं सम्यक् अस्ति, किन्तु उदरे पीडा अस्ति, उदरे वेदना अस्ति, तत् भोजनं न चलति, एतत् भोजनं न चलति, तत् न युज्यते, एतत् न युज्यते. किमपि एकम् अस्ति वा? अस्ति एव, सर्वदा अस्ति. वदतु, किं परिहृत्य वयं कदा स्वस्थतया भवितुं शक्नुमः? सर्वं प्राब्लम् साल्व् कृत्वा शान्त्या विद्यमानम् एकं स्थानम् एतत् इति वदतु. तादृशं सर्वान् एक लैन् मध्ये आनेतुं वयं न शक्नुमः. कोऽपि न शक्नोति. सर्वे अस्मदीयाः भवन्ति चेत् समस्या न भवति इति वक्तुं न शक्यते. इदानीं जनाः किं किं चिन्तयन्ति? वेदनाम् अनुभवन्ति. एका माता दूरवाणीं कृत्वा वर्ल्ड कप् मध्ये भारतस्य पराजयः अभवत् इति रोदनं कृतवती. अहं विनायकस्य समीपे प्रार्थनां कृतवती, अहं किं किं चिन्तितवती. किमपि गृहे अपि न अभवत्, तस्याः पर्सनल् प्राब्लम् अपि न भवति, किन्तु तस्याः बहु रोदनमेव. किमपि एकं कार्यं काल्पनिकं कुत्रापि दूरदर्शने दृष्ट्वा इमेजिनरी कार्यं सर्वं चिन्तयित्वा उपविशति, अथवा फुट्बाल् मैच उत्तिष्ठति उपविशति. एषः चित्तस्य स्वभावः अस्ति. किमपि एकेन सह ऐडेण्टिफै करणीयं. यत्किमपि नास्ति द्वयोः मध्ये एकं गृह्णाति. एतद्वा तद्वा इत्युक्ते तद् गृहीत्वा तेन सह ऐडेण्टिफै कृत्वा अन्येन एकेन सह कलहं करोति. यतः मनः कीदृशम् इत्युक्ते किमपि मनसः कृते एकम् आवश्यकम् आलम्बनं, नो चेत् मनः एव नास्ति. मनः इति एक वस्तु एव न भवति. आलम्बनं कृत्वा फैटिंग कृत्वा पीडयति. अतः निष्कण्टकं स्वराज्य साम्राज्यं कदा भवति इत्युक्ते श्रुतिः वदति यदा आत्मा अन्यः नास्ति. तदेव श्रुति वाक्यं वयम् अत्र स्क्रीन् मध्ये द्रष्टुं शक्नुमः. आत्मा पश्चात्, आत्मा पुरस्तात्, आत्मा दक्षिणतः, आत्मोत्तरतः, आत्मैवेदं सर्वं य एवं पश्यन् एवं मन्वानः एवं विजानन् आत्मरतिः, आत्मक्रीडः, आत्ममिथुनः, आत्मानन्दः सस्वराड् भवति इति वदति. सः कथम् आत्मरतिः, तस्य रतिः, तस्य क्रीडा, तस्य मिथुनं, तस्य आनन्दः सर्वमपि आत्मना सह एव. सः व्यवहरति चेदपि आत्मना सह एव व्यवहारं करोति. संभाषणं करोति चेदपि आत्मना सह एव संभाषणं करोति. पाकं करोति चेदपि आत्मना सह एव, आत्मनि एव पाकं करोति. यः कोऽपि लौकिकव्यवहारः आत्मना सह एव इति श्रुतिः. यः तादृशमस्ति सः स्वराड् भवति. आत्मतः कामः,
आत्मतः संकल्पः, आत्मतः आशा, आत्मतः स्मरः। श्रुतिः एवमेव वर्णयन्ती गच्छति। तस्य सर्वे व्यवहाराः आत्मनि एव अधिष्ठाने अधिष्ठिताः भवन्ति। तदा तत् द्वन्द्वं सर्वं निवृत्तं भवति। मुप्पुडिगल् त्रिपुटी, ईश्वरः, जीवः, जगत्, एतदेकं ट्रिनिटी अस्ति। तदन्यदेकं केस्। ओंकारमाय பொருள் மூணாய் பிரிஞ்சுடனே ஆங்காரமாயி അതിന് താൻ തന്നെ സാക്ഷി ബോധം വരുത്തുവതിന് ആളായി നിന്ന പരമാചാര്യ രൂപ ഹരി നാരായണായ നമഃ. ഏതദേവ ത്രിപുടി. ദ്രഷ്ടാ, ദർശനം, ദൃശ്യം സർവമപി ആത്മവസ്തു एव, चिद्वस्तु एव. एतत् सर्वं वयं शृणुमः, किन्तु निदिध्यासने यदा स्वरूपनिष्ठं दर्शनं तदस्माकं हृदये भवति, तदा तत् अस्मदीयं भवति. तस्मिन् निदिध्यासने हृदये तस्य वस्तुनः दर्शनसमये त्रिपुटीरहितः सः साक्षात्कारः स्वायत्तो भवति. वयं व्यवहारधर्मं परिवर्तयितुं न शक्नुमः, प्रकृतिं परिवर्तयितुं न शक्नुयाम. अन्य प्लेन् गत्वा देवादि योनिषु जनने तत्र स्थितिः भिन्ना स्यात्. सा प्रकृतिः, तत्रत्याः प्रकृतेः नियमः तादृशः, एतस्याः प्रकृतेः एष एव नियमः. अत्रत्य प्रकृतेः नियमं वयं परिवर्तयितुं न शक्नुमः, किन्तु अस्माकं हृदये साक्षात्कारतले तद्वन्द्वरहितं ज्ञानं सम्पन्नं भवति. द्वन्द्वानि, तत्रैव सद्दर्शनस्य एकं श्लोकं वयं द्रष्टुं शक्नुमः. द्वन्द्वानि सर्वाणि अखिलाः त्रिपुट्यः किञ्चित् समाश्रित्य विभान्ति वस्तु तन्मार्गणे स्यात् गलितं समस्तं न पश्यतां सच्चलनं कदापि. सर्वाणि द्वन्द्वानि, सर्वाः त्रिपुट्यः, सर्वे व्यवहाराः किमाश्रिताः इत्युक्ते अहङ्कारमाश्रित्यैव सन्ति. இரட்டைகள் முப்புடிகள் என்றும் ஒன்று பற்றி நிற்பவாம். அவ்வொன்று ஏதென்று கருத்தினில் உள்நாடி கண்டால் கிஞ்சித் சமாஸ்ரித்ய கிமபி ஏகம் ஆலம்பியைவ திஷ்டதி. தஸ்ய மார்கணம் அன்வேஷணம் यदा क्रियते, एषः अहं कः, सुखस्य अनुभोक्ता अहं कः, दुःखस्य अनुभोक्ता एषः अहं कः, कोपकर्ता अहं कः, नेत्राभ्यां रूपं पश्यामि, कर्णाभ्यां शब्दं शृणोमि, नासिकया जिघ्रामि, जिह्वया रुचिं करोमि, शयानः स्वप्नं पश्यामि. एतत् सर्वं कः करोति? येन रूपं रसं गन्धं शब्दान् स्पर्शांश्च मैथुनान् सर्वमपि कः अनुभवति? एतस्य उत्तरं किम्? कोऽपि पश्यति, सः कः? अहम्, अहम्, मम स्वरूपं किम् इति अन्वेषणे एतत् सर्वमपि द्वन्द्वं गलितं भवति. न पश्यतां सच्चलनं कदापि. यदा सर्वस्य अधिष्ठानरूपेण विद्यमानस्य वस्तुनः दर्शनं कृतवान्, पुनः तस्य चलनं नास्ति, तस्य संभ्रमः नास्ति, चाञ्चल्यं नास्ति, द्वन्द्वं नास्ति, एकत्वनिश्चयः. तदेव द्वन्द्वं विना पुरुषः स्त्री, सुखं दुःखं, शीतम् उष्णम् एतत् किमपि न. तस्यां स्थितौ विद्यमानस्य कोऽपि भेदः अपि न, व्यवहारः न, स्वार्थव्यवहारोऽपि. यतः स्वार्थः नास्ति चेदेव द्वन्द्वं नास्ति इति वक्तुं शक्यते. स्वार्थः अहङ्कारः नास्ति चेत् व्यवहारोऽपि नास्ति. व्यवहारो दृश्यते चेदपि तत् अकर्म एव. अतः एतत् कः भावयितुं शक्नुयात्? एषः तु तत्त्वविदः आत्मानुभवैकवेद्यः विषयः. अतः व्यवहारनियमः न. यतः अद्वैते किमपि व्यवहारनियमः न. सर्वं शृणुमः, एतत् सर्वमपि वयं शृणुमः, तस्य विचारः करणीयः इत्येव एतस्य सर्वस्य सन्देशः. द्वन्द्वेषु त्रिपुटीषु सत्सु अपि एतस्य सर्वस्य पृष्ठतः अधिष्ठानरूपेण विद्यमानस्य तस्य सद्वस्तुनः अन्वेषणं करोतु.
एषः अहङ्कारः, एषा अहं वृत्तिः या अस्ति तस्य चलनं पश्यतु। तत् कर्तृत्वं कुत्र उदेति, भोक्तृत्वं कुत्र सम्भवति, तस्य कर्तुः स्वरूपं किं, भोक्तुः स्वरूपं किम्, अहम् अहम् इति एतत् कुत्र स्फुरति, कुत्र गलितं सत् तद् उत्तिष्ठति, तदा एव वयं ज्ञातुं शक्नुमः। अन्यसमये विचारः न भवति। यदा कोऽपि अस्मान् सम्यक् तर्जयति तदा अस्माकम् अन्तस्तात् एकं नृत्यति, तदानीं तस्य एकान्ते उपविश्य विचारः कर्तव्यः। एषः कः, एषः यः उत्थाय आगच्छति तस्य स्वरूपं किं, तस्य दर्शने अहङ्कारः, कर्तृत्वभोक्तृत्वरूपः सः अहङ्कारः हृदये विलीनः भवति। तत्र स्वयं प्रकाशं चिद्वस्तु ईश्वरस्वरूपं स्वयमेव, एतदेव आत्मस्वरूप दर्शनम् इति वयं वेदान्तशास्त्रे वदामः। एतस्य सर्वस्य शुद्धीकरणाय उपनिषत् अस्मान् एताः क्रियाः बोधयति। एतदर्थमेव एताः सर्वाः क्रियाः, अग्निकार्याणि, तस्य स्वयं प्रकाशस्य वस्तुनः दर्शनं यः कृतवान् सः कदापि कस्यामपि स्थितौ सः विचलितः न भवति। वयं बहूनाम् उदाहरणं दृष्टवन्तः। गान्धीजी उदाहरणानि अपि सन्ति, रमणभगवतः जीवने तादृश उदाहरणानि सन्ति। तत्र युद्धं भवतु, तत्र व्यवहारे भोगः वा भवतु, तत्र व्यवहारे संसारः भवतु, व्यवहारेषु सर्वेषु सत्स्वपि सर्वासु अवस्थास्वपि एषः लोकः इति यः अस्ति सः कदापि एक रेडिमेड लोकः नास्ति, सिद्धं वस्तु इति नास्ति। वयं किमपि सिद्धं निर्मातुं न शक्नुमः। यथा नदी प्रवहति तथा एषः लोकः प्रवहति एव। तत्त्ववित् किं करोति, सः तत्र अन्तः जले न पतति, सः तटस्थः भूत्वा तटे स्थित्वा एतस्य सर्वस्य अबाधितरूपेण साक्षिरूपेण विद्यमान चैतन्ये अवस्थितो भूत्वा तत्त्वज्ञानी चलनं विना भवति। तस्य ज्ञानस्य प्राप्त्यै वयं विचारं कुर्मः। तदर्थम् उपनिषत् अस्मान् सर्वान् अग्रिमे नयति। एतस्य स्वरूपं किम्, आत्मनः स्वरूपं कथमस्ति, यथा विस्फुलिङ्गाः भवन्ति इति अग्रिम उदाहरणे आत्मनः स्वरूपं जगतः प्रकाशः कथं भवति इति अग्रिममुण्डके तस्य प्रदर्शनं श्रुतिः करोति। तस्य विचारं, चिन्तनम्, अध्ययनम् अग्रिमवर्गे वयं विस्तरेण करिष्यामः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः। हरिः ओम तत्सत्। श्रीरामकृष्णार्पणमस्तु।